मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपावसुन्धरा ऋग्वेदोदयजुर्वेदः सामवेदो हदर्वणः अङ्गैश्च सहिता सर्वे कलशाम्बुसमाश्रिताः आयान्तु देवपूजार्थं दुर्दक्षेकारकाः ॐ कलशे एषु धावति पवित्रे परशिच्यते उग्धैर्यज्ञेषु वर्धते ॐ आपो वा इदगं सर्वं विश्वाभूतान्यापः प्राणाव आपः पशव आपो नमापो मृतमापः सम्राडापो विराडापः छन्दागुंशापो ज्योतिगुंशापो यजोगुंशापः सत्यमापः सर्वा देवता आपो भूर्भुवस्वरापवों गंगे च यमुने चैव गोदावरी सरस्वती नर्मदा सिंधु कावेरी जलेऽस्मिन् सन्निधिं कुरुः ॐ ॐ ॐ इति त्रिवारमभिमन्त्र्य कलशोदकेन पूजा द्रव्याणि